मुनित्रयं नमस्कृत्य तदुक्तैः परिभाव्य च वैयाकरणसिद्धान्त कौमुदीयं विरच्यते। सर्वनाम शब्दाः पठ्यमानः आसन्। तत्र सर्वनाम संज्ञा कदा न भवति इति कानिचन सूत्राणि वर्तन्ते। बहुव्रीहौ चिकीर्षिते सर्वनाम संज्ञा न भवति इत्युक्तम्। पुनः संज्ञोपसर्जनीभूताः सर्वादयः सर्वनाम संज्ञां न प्राप्नुवन्ति। कस्यचित् नाम सर्वः विश्वः इत्यस्ति चेत् तदा सर्वनाम संज्ञा न भवति इत्युक्तम्। अग्रिमं सूत्रमस्ति तृतीया समासे। तृतीया समासे सर्वनाम संज्ञा न भवति इति सूत्रस्य अर्थः। पञ्च तृतीया समासः इत्यनेन तृतीया तत्पुरुष समासः गृह्यते। तृतीया तत्पुरुष समासः चेत् सर्वनाम संज्ञा न भवति। उदाहरणार्थं मासपूर्वाय इत्यस्ति। मासेन पूर्वः मासपूर्वः इति तृतीया तत्पुरुष समासः। अत्र पूर्वशब्दः वर्तते। पूर्वशब्दस्य सर्वनाम संज्ञा भवेत्, किन्तु तृतीया तत्पुरुष समासः इति कारणेन पूर्वशब्दस्य सर्वनाम संज्ञा नास्ति। अतः मासपूर्वाय इति रूपं। रामाय इत्यत्र यथा तद्वत् मासपूर्वस्मै इति रूपं न भवति। न केवलं तृतीया समासे, तृतीया समासार्थ वाक्येपि न। तृतीया समासस्य विग्रहवाक्यं यत् तत्रापि सर्वनाम संज्ञा न भवति। मासेन पूर्वाय, मासेन पूर्वाय मासपूर्वाय, मासेन पूर्वाय इति विग्रहवाक्यं। विग्रहवाक्ये अपि सर्वनाम संज्ञा नास्ति। समस्ते पदेपि सर्वनाम संज्ञा नास्ति। अस्तु, एवञ्च तृतीया समासे सर्वनाम संज्ञा न भवति। अग्रिमं सूत्रं द्वन्द्वे च। द्वन्द्वे द्वन्द्वसमासे अपि सर्वनाम संज्ञा न। द्वन्द्वे उक्तसंज्ञा न भवति। उदाहरणं वर्णाश्रमेतराणां। वर्णाश्च आश्रमाश्च इतरे च। वर्णाश्रमेतराः षष्ठी बहुवचनं वर्णाश्रमेतराणाम्। अत्र द्वन्द्वसमासः। द्वन्द्वसमासे सर्वनाम संज्ञा नास्ति। अतः सुडागमः न भवति। वर्णाश्रमेतरेषाम् इति रूपं न भवति। रामाणाम् इत्यत्र यथा नुडागमः कृतः तथा अत्रापि नुट्। अत्र इतरशब्दस्य सर्वनाम तन्नास्ति। समुदायस्य एव अयं निषेधः, न तु अवयवानाम्। अस्य द्वन्द्व समास समुदायः यः वर्तते, वर्णाश्रमेतर शब्दः यः अस्ति, तस्य एव अयं निषेधः। एवञ्च विग्रहवाक्ये सर्वनाम संज्ञा अस्त्येव। वर्णाश्च आश्रमाश्च इतरे च इति विग्रहवाक्यं दर्शितम्। अतः अत्र सर्वनाम संज्ञा अस्ति, किन्तु समुदायस्य सर्वनाम संज्ञा नास्ति। एवञ्च वर्णाश्रमेतर समुदायस्य सर्वनाम संज्ञा नास्ति। इतरशब्दस्य अत्रापि सर्वनाम संज्ञा अस्त्येव, केवलं वर्णाश्रमेतर समुदायस्य सर्वनाम संज्ञा नास्ति। यदि इतरशब्दस्य सर्वनाम संज्ञा अस्ति, समुदायस्यैव सर्वनाम संज्ञा न इति स्वीक्रियते, तर्हि अत्र प्रश्नः भवति। सुडागमः
आमि सर्वनाम्नः सुट् इति सूत्रेण विधीयते। सूत्रं दर्शयिष्यामि। तत्र कश्चन विशेषः अस्ति, पूर्वं न उक्तं तत्। आमि सर्वनाम्नः सुट् इति सुडागम विधायकं सूत्रम्। इदानीं वर्णाश्रमेतर शब्दः वर्तते। वर्णाश्रमेतर आमिति प्रत्ययः। वर्णाश्रमेतर समुदायस्य सर्वनामसंज्ञा नास्ति इत्युक्तं, किन्तु अवयवानाम् अस्त्येव, अतः इतर शब्दस्य सर्वनामसंज्ञा अस्ति। वर्णाश्रमेतर समुदायस्य सर्वनामसंज्ञा नास्ति। यदि अवयवस्य सर्वनामसंज्ञा वर्तते तर्हि आमि सर्वनाम्नः सुट् इति सूत्रं सप्तमे अध्याये प्रथमे पादे अस्ति। अर्थात् इदम् अङ्गाधिकारे वर्तते। अङ्गस्य इति सूत्रमस्ति। षष्ठाध्यायस्य चतुर्थपादस्य प्रथमं सूत्रं। ततः आरभ्य अङ्गाधिकारः वर्तते, अर्थात् अङ्गस्य इति पदम् अनुवर्तते। सप्तमाध्याये सर्वेषु पादेषु अपि अङ्गस्य इति पदम् अनुवर्तते। एवञ्च पञ्चसु पादेषु, षष्ठाध्यायस्य चतुर्थः पादः, सप्तमाध्यायस्य चत्वारः पादाः, पञ्चसु पादेषु अङ्गाधिकारः अस्ति। अङ्गाधिकारे तदन्तग्रहणं क्रियते। काचित् परिभाषा अस्ति, अग्रे ग्रन्थे एव वर्तते कौमुद्यां, तदा एव परिभाषां वदामि। किन्तु अर्थः अयम्, अङ्गाधिकारे तदन्तस्य ग्रहणं भवति। यस्मात् कार्यं विधीयते तदन्तस्य ग्रहणम्। उदाहरणार्थम् अत्र सर्वनाम्नः सुट् इत्युक्तं, सर्वनाम्नः सुडागमः भवति इत्युक्तं। तदन्तस्य ग्रहणम् इत्यस्य कः अर्थः? सर्वनामान्तस्य तदन्त, सर्वनामान्तात् सुट् भवति इत्यर्थः। एवञ्च तदन्तग्रहणं वर्तते। अतः अत्र इतरशब्दस्य सर्वनामसंज्ञा अस्ति चेत् सर्वनामान्तात् सुट् इति सूत्रस्य अर्थः। एवञ्च सर्वनामान्तशब्दः वर्णाश्रमेतरशब्दः, अतः अत्रापि सुट् भवत्येव। प्रश्नः कः? अवयवानां सर्वनामसंज्ञा अस्ति इत्युक्तम्। अवयवस्य अर्थात् इतरशब्दस्य इति सर्वनामसंज्ञा अस्ति, तर्हि सुडागमविधायकं सूत्रम् अङ्गाधिकारे वर्तते इति कारणात् तदन्तग्रहणं भवति। अर्थात् तदन्तात् सुट् इति वक्तव्यम्। एवञ्च इतरशब्दान्तात्, अत्र सर्वनाम्नः इत्यस्ति सूत्रे, एवञ्च सर्वनामान्तात् सुट् इत्यर्थः। वर्णाश्रमेतरशब्दः सर्वनामान्तः, अतः सुट् भवत्येव। तस्मात् वर्णाश्रमेतरेषाम् इत्येव खलु रूपं भवेत्। एवञ्च निषेधस्य किं प्रयोजनम् इति प्रश्नः। अतः उच्यते सूत्रस्य अर्थः तथा न। अत्र सूत्रस्य अर्थः अन्यथा वर्तते। अत्र वृत्तिं पश्यन्तु। अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य, अवर्णान्तात् इति कृतमस्ति, सर्वनामान्तात् इति वृत्तिः न कृता। अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य इति कृतम्। एवञ्च आम् प्रत्ययः
अवर्णान्तात् परे भवेत् सर्वनाम्नः विहितः भवेत् वर्णाश्रमेतर शब्दः अवर्णान्तः अवर्णान्तात् आमस्ति सर्वनाम्नः विहितः भवेत् आम् किन्तु वर्णाश्रमेतर इति समुदायस्य सर्वनामसंज्ञा नास्ति अतः सर्वनाम्नः विहितः आम्ना वर्णाश्रमेतर समुदायस्य सर्वनामसंज्ञा नास्ति एवञ्च सर्वनाम्नः विहितः आम्ना अत्र अतः सुडागमः न भवति अस्तु एवञ्च सर्वनामान्तस्य इति अर्थो न अवर्णान्तात् परस्य सर्वनामान्तात् परस्य इति अर्थः न वक्तव्यः अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य इति व्याख्येयम् सर्वनाम्नः विहितत्वं नास्ति किमर्थं वर्णाश्रमेतर इति समुदायस्य सर्वनामसंज्ञा नास्ति द्वन्द्वे च इति द्वन्द्वसमासे सर्वनामसंज्ञायाः निषिद्धत्वात् एवञ्च सर्वनाम्नः विहितत्वं नास्ति अतः सुडागमः न भवति तस्मात् वर्णाश्रमेतराणाम् इत्येव रूपं सिद्ध्यति तदेव अत्र चर्चितमस्ति पुनः द्वन्द्वे च इति सूत्रं पश्यामः द्वन्द्वे उक्तसंज्ञान वर्णाश्रमेतराणां समुदायस्य एव अयं निषेधः न तु अवयवानां सर्वनामसंज्ञा न निषिध्यते न च एवमिति स्वीक्रियते तदन्तविधिना अंगाधिकारे वर्तते इति कारणात् तदन्तविधिना सुट् प्रसंगः सुट् प्राप्यते खलु इति चेत् न किमर्थं न सर्वनाम्नः विहितस्य आमः सुट् इति व्याख्या तत्त्वात् सर्वनामान्तात् सुट् इत्यर्थो न सर्वनाम्नः विहितस्य आमः सुट् इत्यर्थः वर्णाश्रमेतर समुदायस्य सर्वनामसंज्ञा नास्ति इति कारणेन सर्वनाम्नः विहितत्वम् आमः नास्ति अतः सुडागमः अपि न भवति अस्तु एवञ्च द्वन्द्वे सर्वनामसंज्ञा नास्ति इत्युक्तं तस्य बाधकं सूत्रम् अग्रिमं विभाषाजसि सर्वत्र सर्वनामसंज्ञा नास्ति इति प्राप्ते विभाषाजसि जसाधारं यत्कार्यं शीभावाक्यं तत्र कर्तव्ये द्वन्द्वे उक्तसंज्ञा वा स्यात् एवञ्च शी इति आदेशे कर्तव्ये शी इति आदेशः सर्वनामसंज्ञा अस्ति चेदेव भवति जसः शी इति सूत्रं पूर्वं पठितं जस् प्रत्ययस्य स्थाने शी इत्यादेशः भवति सर्वनामसंज्ञा वर्तते चेत् शी इति आदेशे कर्तव्ये द्वन्द्वे सर्वनामसंज्ञा विकल्पेन भवति उदाहरणार्थं तदेव उदाहरणं वर्णाश्रमेतर शब्दस्य शी इत्यादेशे कर्तव्ये सर्वनामसंज्ञा विकल्पेन अतः वर्णाश्रमेतरे वर्णाश्रमेतराः शी इत्यादेशे कृते वर्णाश्रमेतरे इति रूपम् आदेशे कृते वर्णाश्रमेतराः रामाः इति वृत्तिः अस्ति जसाधारं यत्कार्यं शीभावाक्यं जसाधारम् इत्यत्र जस् आधारः जसः स्थाने शी इत्यादेशः भवति जस् आधारः यस्य सः जसाधारः जसाधारं कार्यम् अत्र जसाधारं यत्कार्यं शीभावाक्यं शी इत्यादेशस्य आधारः जस् जसः स्थाने शी इत्यादेशः भवति तत्र कर्तव्ये तस्मिन् कर्तव्ये द्वन्द्वे उक्तसंज्ञा विकल्पेन भवति एवञ्च शी इत्यादेशे कर्तव्ये विकल्पेन सर्वनामसंज्ञा द्वन्द्वे अतः रूपद्वयम् शीभावं प्रत्येव विभाषा इत्युक्तं शीभावे कर्तव्ये एव विकल्पः एवञ्च अकचि कर्तव्ये सर्वनामसंज्ञा नास्ति एव द्वन्द्वे च इति निषिद्धत्वात् अकच् प्रत्ययस्य विषये पूर्वमुक्तम् अकच् प्रत्ययः अपि सर्वनामसंज्ञा अस्ति चेदेव भवति
अन्यथा कप् प्रत्ययः भवेत्। अकचि कर्तव्ये सर्वनामसंज्ञा न भवति। किमर्थं? द्वन्द्वे च इति उक्तं, द्वन्द्वसमासे सर्वनामसंज्ञा नास्ति, केवलं शी इत्यादेशे कर्तव्ये एव विकल्पः। अतः अकचि कर्तव्ये सर्वनामसंज्ञा नास्ति, तस्मात् कप् प्रत्ययः एव। वर्णाश्रमेतरकाः, अत्रापि जस् अस्ति, किन्तु अकचि कर्तव्ये सर्वनामसंज्ञा नास्ति, अतः कप् प्रत्ययः भवति। एवञ्च वर्णाश्रमेतरक शब्दः इदानीं, तस्मात् जस् वर्णाश्रमेतरकाः इति रूपम्। अस्तु। एवञ्च द्वन्द्वसमासे सर्वनामसंज्ञा नास्ति इत्युक्तं, किन्तु शी इत्यादेशे कर्तव्ये सर्वनामसंज्ञा विकल्पेन भवति इति अनेन सूत्रेण निरूपितम्। अग्रिमं सूत्रं प्रथमचरमतयाल्पार्थ कतिपयनियमाश्च। एतेषाम् अपि सर्वनामसंज्ञा विकल्पेन भवति। एते जसः कार्यं प्रति उक्तसंज्ञाः वा स्युः। एवञ्च जसः स्थाने शी इत्यादेशे कर्तव्ये सर्वनामसंज्ञा एतेषां विकल्पेन। तत्र एतेषु नेमशब्दस्य सर्वनामसंज्ञा वर्तते सर्वत्र। सर्वादीनि सर्वनामानि इत्यस्मिन् सूत्रे नेमशब्दः पठितः। एवञ्च सर्वत्र सर्वनामसंज्ञा प्राप्ता जसि विकल्पः। प्रथमचरम इत्यादीनां सर्वनामसंज्ञा एव न प्राप्ता, जसि विकल्पः। अस्तु। नेमशब्दस्य प्राप्ता सर्वनामसंज्ञा विकल्प्यते। प्रथमचरम इत्यादीनां सर्वनामसंज्ञा एव न प्राप्ता, जसि विकल्प्यते। प्रथमशब्दस्य विकल्पेन सर्वनामसंज्ञा जसि चेत् प्रथमे प्रथमाः इति रूपं। शेषं रामवत्। किमर्थं रामवत्? अन्यत्र सर्वनामसंज्ञा नास्ति, जसि केवलं विकल्पेन सर्वनामसंज्ञा। प्रथमचरम तय इत्यस्ति, तय इत्यनेन तय प्रत्ययान्ताः गृह्यन्ते। तय प्रत्ययः ततः तदन्ताः ग्राह्याः। तयप् इति प्रत्ययः, तदन्ताः ग्राह्याः। उदाहरणार्थं द्वितय, तयप्रत्यय, द्विशब्द तयप्रत्यये द्वितय इति रूपम्। एवञ्च द्वौ अवयवौ अस्य इत्यर्थे द्वितय इति रूपं। तयप्रत्ययः अवयवार्थे भवति। अस्य विकल्पेन सर्वनामसंज्ञा, अतः द्वितये द्वितयाः इति रूपम्। शेषं रामवत्, अन्यत्र सर्वनामसंज्ञा नास्ति, अतः रामवत्। नेमशब्दस्य सर्वनामसंज्ञा सर्वत्र प्राप्ता, जसि विकल्पः। जसि नेमे नेमाः इति रूपं। शेषं सर्ववत्, अन्यानि रूपाणि सर्वशब्दवत् चरन्ति। किमर्थम्? अन्यत्र सर्वनामसंज्ञा नित्यम् अस्त्येव। अत्र एकं वार्तिकं वर्तते। विभाषा प्रकरणे तीयस्य ङित्सु उपसंख्यानम्। विभाषा प्रकरणे, विभाषा जसि इति पूर्वं वर्तते, तस्मिन् अधिकारे तीयस्य अर्थात् तीयप्रत्ययान्तस्य ङित्सु परेषु विकल्पेन सर्वनामसंज्ञा इति वक्तव्यम्। तीयप्रत्ययान्तस्य ङित्सु परेषु विकल्पेन सर्वनामसंज्ञा। सूत्रेण जसि एव सर्वनामसंज्ञा विकल्प्यते, अनेन वार्तिकेन ङित्सु सर्वनामसंज्ञा विकल्प्यते। एवञ्च ङे इति प्रत्ययः ङित्, अतः विकल्पेन सर्वनामसंज्ञा। तस्मात् सर्वनामसंज्ञा वर्तते चेत् सर्वनाम्नः स्मै इत्यनेन स्मै इत्यादेशः द्वितीयस्मै विकल्पेन, अतः द्वितीयाय। एवं सप्तम्यां द्वितीयस्मिन् द्वितीये ङित् प्रत्ययः, अतः विकल्पेन सर्वनामसंज्ञा। एवं तीयप्रत्ययान्तः चेत् ङित्सु विकल्पेन सर्वनामसंज्ञा, जसि अपि विकल्पेन सर्वनामसंज्ञा। एवं तृतीयः, तृतीय शब्दः अपि
इदं तीयप्रत्ययस्य विषये उक्तम् एवञ्च जसि नास्ति तीयप्रत्ययान्तस्य ङित्सु केवलं विकल्पः जसि विकल्पः न उक्तः तत्र तया इत्युक्तं तयप्रत्ययः अन्यः तीयप्रत्ययः अन्यः तयप्रत्ययान्तस्य जसि विकल्पः तीय इति अन्यः प्रत्ययः तीयप्रत्ययान्तस्य ङित्सु विकल्पः उक्तः अतः द्वितीयाः ङित्सु विकल्पेन सर्वनामसंज्ञा द्वितीयस्मै द्वितीयाय द्वितीयस्मिन् द्वितीये इत्येवम् एवं तृतीयशब्दस्यापि तृतीयशब्दः अपि तीयप्रत्ययान्तः अर्थवद्ग्रहणे ग्रहणात् नेह अर्थवतः ग्रहणं तीय इति कश्चन प्रत्ययः अस्ति अर्थवान् अर्थवतः ग्रहणे न अनर्थकस्य ग्रहणम् इति काचित् परिभाषा अतः तीय प्रत्ययान्तः इत्यनेन पटुजातीय इति शब्दः न गृह्यते पटुजातीय इत्यत्रापि तीय इत्यस्ति अन्ते किन्तु अयं जातीयर् इति प्रत्ययः एते सर्वेपि तद्धितप्रत्ययाः कः अर्थः इति व्याख्यानेऽपि अस्ति अथवा अग्रे द्रष्टुं शक्यते जातीयर् इति प्रत्ययः जातीयर् प्रत्यये तीय इत्यस्ति किन्तु अत्र जातीय इति प्रत्ययस्य कश्चन अर्थः अस्ति तीय इत्यस्य कोऽपि अर्थः नास्ति जातीयर् प्रत्यये विद्यमानस्य तीय इत्यस्य अर्थः नास्ति समुदायस्य एव जातीय इति समुदायस्य एव अर्थः एवञ्च अर्थवतः ग्रहणे तीय इति यः प्रत्ययः अस्ति तृतीय द्वितीय इत्यादौ तस्य कश्चन अर्थः वर्तते अर्थवतः तीय इत्यस्य ग्रहणे अनर्थकस्य तीय इत्यस्य ग्रहणं न भवति जातीय इत्यत्र विद्यमानस्य तीय शब्दस्य अर्थः नास्ति अतः अस्य जातीय इत्यस्य ग्रहणं न भवति एवञ्च पटुजातीय इत्यत्र सर्वनामसंज्ञा नास्ति तीय प्रत्ययः चेदेव सर्वनामसंज्ञा तीय प्रत्ययः संख्यावाचकात् शब्दात् भवति अस्तु एवञ्च अत्र सर्वनामशब्दः समाप्तः अग्रे निर्जर इति शब्दः अस्ति एतावता एकवारम् अष्टाध्यायीं पश्यामः सर्वनामसंज्ञाविधायकानि सूत्राणि प्रथमे अध्याये प्रथमे पादे वर्तन्ते सर्वादीनि सर्वनामानि इत्यतः आरभ्य अन्तरं बहिर्योगोपसंव्यानयोः इत्यन्तं सर्वनाम संज्ञासम्बद्धानि सूत्राणि सर्वादीनि सर्वनामानि इत्यनेन सर्वाणि गणे ये वर्तन्ते तेषां सर्वनामसंज्ञा विधीयते तत्र गणसूत्रत्रयमासीत् पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायां समज्ञाधनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः इति गणसूत्रं संहत्य 35 शब्दाः सर्वादिगणे वर्तन्ते तेषां सर्वनामसंज्ञा विहिता विभाषा दिक्समासे बहुव्रीहौ इति सूत्रमस्ति इदं सूत्रम् अजन्तस्त्रीलिङ्गप्रकरणे निरूपितमस्ति अत्र पुल्लिङ्गप्रकरणे नास्ति अतः इदं त्यजामः न बहुव्रीहौ इत्युक्तं बहुव्रीहौ चिकीर्षते सर्वनामसंज्ञा नास्ति तृतीया समासे अग्रिमं सूत्रं तृतीया समासेऽपि सर्वनामसंज्ञा नास्ति द्वन्द्वे च इत्यग्रिमं सूत्रं द्वन्द्वसमासेऽपि सर्वनामसंज्ञा नास्ति विभाषा जसि जसः स्थाने शी इत्यादेशे कर्तव्ये द्वन्द्वे सर्वनामसंज्ञा विकल्पेन वर्तते ततः प्रथमचरमतयाल्पार्थकतिपयनियमाश्च इत्युक्तम् एतेषामपि जसि विकल्पेन सर्वनामसंज्ञा नेमशब्दस्य सर्वत्र सर्वनामसंज्ञा प्राप्ता जसि विकल्प्यते ततः पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायां संज्ञायाम् एतेषामपि सर्वत्र सर्वनामसंज्ञा प्राप्ता सर्वादीनि सर्वनामानि इत्यनेन जसि विकल्पः समज्ञाधनाख्यायां स्वशब्दस्य अपि जसि विकल्पेन सर्वनामसंज्ञा अन्तरं बहिर्योगोपसंव्यानयोः अन्तरशब्दस्यापि जसि विकल्पेन सर्वनामसंज्ञा
अन्यत्र सर्वनामसंज्ञा अस्ति एव एतेषां पूर्वपरादीनाम्। अस्तु इत्येवं सर्वनामसंज्ञा विधायकानि। ततः वार्तिकद्वयम् उक्तं। तीयस्य ङित्सु उपसंख्यानम् इत्युक्तं। तीयप्रत्ययान्तः चेत् ङित्सु विकल्पेन सर्वनामसंज्ञा इत्येकं वार्तिकं। पुनश्च संज्ञोपसर्जनीभूताः न सर्वादयः इति एकं वार्तिकं। संज्ञाभूतश्चेत् अथवा उपसर्जनीभूतश्चेत् सर्वनामसंज्ञा नास्ति इत्येवं वार्तिकद्वयं पठितम्। एतावन्ति सूत्राणि वार्तिकानि च सर्वनाम संज्ञा संबद्धानि वर्तन्ते। अस्तु, प्रश्नः अस्ति वा अत्र? इदानीम् अत्र पश्यन्तु किम् अस्माभिः पठितम् इति ज्ञायते। इदं रूपचन्द्रिका पुस्तकमस्ति। रामशब्दः, ततः परं सर्वशब्दः। सर्वे जसषि इत्यनेन ईकारः, अतः सर्वे। अन्यत्र रामशब्दवदेव सर्वस्मै, सर्वनाम्नः स्मै इति आदेशः। सर्वस्मात् ङसिञ्योः स्मात् स्मिनौ, सर्वस्मिन् ङसिञ्योः स्मात् स्मिनौ इत्यनेन स्मिन् इति आदेशः। सर्वेषाम् आमि सर्वनाम्नः सुट् इत्यनेन सुडागमः। अन्यानि रूपाणि रामशब्दवदेव, केवलम् अत्र रूपं परिवर्तते। ततः परं कतरशब्दः। कतरशब्दः डतरप्रत्ययान्तः, डतर डतम इति सर्वादिगणे पठितमस्ति। अयं डतरप्रत्ययान्तः शब्दः, अतः सर्वनामसंज्ञा अस्ति। एवञ्च कतरः कतरौ कतरे, कतरस्मै कतरस्मात् कतरस्मिन् कतरेषाम् इत्येवं रूपाणि। ततः कतमशब्दः डतमप्रत्ययान्तः शब्दः अयम्, अतः सर्वनामसंज्ञा अस्ति। अतः कतमः कतमौ कतमे, कतमस्मै कतमस्मात् कतमस्मिन् कतमेषाम् एतानि रूपाणि परिवर्तन्ते। एवमेव विश्व, अन्य, अन्यतर, इतर, त्व, सम, सीम एते सर्वेपि अकारान्ताः शब्दाः। एतेषां सर्वेषाम् एवमेव प्रक्रिया। विश्वः, विश्वौ, विश्वे, विश्वस्मै, विश्वस्मिन् इत्यादीनि रूपाणि। उभयशब्दः, तत्र उपशब्दस्य द्विवचनं केवलम्। उभौ उभौ, उभाभ्याम् उभाभ्याम्, उभयोः उभयोः, एकवचनं बहुवचनं च नास्ति। उभयशब्दस्य द्विवचनं नास्ति, अतः उभयः उभये, उभयम् उभयान्, उभयस्मै उभये, एवम् उभयस्मिन् उभयेषु उभयशब्दः। नेमशब्दः, नेमशब्दस्य सूत्रमिदानीमेव पठितं। प्रथमचरमतयाल्पार्थकतिपय नेमाश्च। नेमशब्दस्य सर्वत्र सर्वनामसंज्ञा अस्ति, जसि विकल्पेन सर्वनामसंज्ञा। अतः नेमः नेमौ, नेमे नेमाः इति रूपद्वयम्। अन्यत्र सर्वनामसंज्ञा अस्ति एव, अतः नेमस्मै नेमस्मात् नेमस्मिन्, एवं नेमेषाम्। पूर्वशब्दः, पूर्वशब्दस्य सर्वनामसंज्ञा वर्तते पूर्वपरावर इति सूत्रेण। अतः तस्य जसि विकल्पः पूर्वे पूर्वाः। अग्रे पूर्वादिभ्यः नवभ्यः वा इत्येकं सूत्रं पठितमस्ति। पूर्वादिभ्यः नवभ्यः स्मात् स्मिनौ विकल्पेन भवतः, अतः रूपद्वयं दत्तमस्ति। पूर्वस्मात् पूर्वात्, पूर्वस्मिन् पूर्वे, विकल्पेन एतौ आदेशो भवतः। पूर्वादिभ्यः नवभ्यः वा इत्युक्तम्। अन्यत्र तु सर्वनामसंज्ञा अस्ति, अतः अन्यानि सूत्राणि प्रवर्तन्ते। पूर्वेषां, पूर्वस्मै एतानि कार्याणि भवन्ति। स्वशब्दः, स्वशब्दस्यापि सुमज्ञाधनाख्यायाम् इत्यनेन विकल्पेन, जसि विकल्पेन सर्वनामसंज्ञा अस्ति, अतः स्वः, स्वौ, स्वे, स्वाः रूपद्वयम्। पूर्वादिभ्यः नवभ्यः इत्यनेन स्मात्स्मिनौ विकल्पेन, अतः तत्रापि रूपद्वयम्। सर्वस्मात्, स्वस्मात्, स्वात्, स्वस्मिन्, स्वे रूपद्वयमस्ति। अन्यत्र सर्वनामसंज्ञा अस्ति एव, अतः स्वेषां, स्वस्मै इति रूपे। ततः प्रथमशब्दः, प्रथमचरम तयाल्पार्थकतिपयनियमाश्च इत्यनेन जसि केवलं सर्वनामसंज्ञा विकल्पेन, अन्यत्र सर्वनामसंज्ञा नास्ति एव, अतः प्रथमः प्रथमौ
प्रथमे प्रथमाः सर्वनामसंज्ञा विकल्पेन अन्यत्र सर्वनामसंज्ञा एव नास्ति अतः रामशब्दवत् रूपाणि प्रथमाय प्रथमात् प्रथमस्य प्रथमे प्रथमानाम् इत्यादि। एवं चरमशब्दस्यापि जसि एव सर्वनामसंज्ञा विकल्पेन अन्यत्र सर्वनामसंज्ञा एव नास्ति अतः चरमः चरमौ चरमे चरमाः विकल्पः अन्यत्र नास्ति। चरमाय चरमात् चरमे चरमेषु। ततः द्वितीयशब्दः तीयस्य ङित्सु उपसंख्यानम् इत्युक्तम्। ङित्सु विकल्पेन सर्वनामसंज्ञा इति अतः द्वितीयः द्वितीयो द्वितीयाः अत्र सर्वनामसंज्ञा नास्ति एव अतः रामशब्दवत् द्वितीयं द्वितीयो द्वितीयान् द्वितीये द्वितीयाभ्यां द्वितीयैः ङित्सु विकल्पेन सर्वनामसंज्ञा अतः रूपद्वयं द्वितीयस्मै द्वितीयाय द्वितीयस्मात् द्वितीयात्। षष्ठ्याम् एकमेव रूपं सर्वनामसंज्ञा अस्ति चेदपि रूपपरिवर्तनं न भवति। सप्तम्यां द्वितीयस्मिन् द्वितीये विकल्पेन सर्वनामसंज्ञा अतः रूपद्वयम्। एवं तृतीयशब्दस्यापि अग्रिमः तृतीयस्मै तृतीयाय इत्यादीनि रूपाणि। तृतीयस्मात् तृतीया तृतीयस्मिन् तृतीये इत्येवम्। अस्तु एवं सर्वेपि सर्वनामशब्दाः एतावता पठिताः। अग्रिमः शब्दः निर्जरशब्दः अकारान्तः पुल्लिङ्गः निर्जरशब्दः। इदं चौकम्बातः प्रकाशितम् अस्ति पुस्तकं रूपचन्द्रिका। सो इट्स् पब्लिश्ड चौकम्बा संस्कृत सीरीस् वाराणसी तः प्रकाशितं पुस्तकं रूपचन्द्रिका इति लघुपुस्तकमस्ति। तत्र कौमुद्यां यानि रूपाणि साधितानि सर्वाण्यपि रूपाणि दत्तानि। अस्तु मतीय इति तीयप्रत्ययान्तः शब्दः न। तीय इति बहुत्र भवितुमर्हति किन्तु संख्यावाचकशब्दादेव तीय इति प्रत्ययः भवति। अस्तु पुनः कौमुदीं गच्छामः चेत् निर्जर अमरा निर्जरा देवाः इति अमरकोशे अस्ति। निर्जराः देवाः येषां जरा नास्ति ते निर्जराः। निर्गता जरा यस्मात् सः निर्जरः। एवञ्च जरा इति आकारान्तः शब्दः समासे कृते ह्रस्वः भवति अतः निर्जर इति ह्रस्वाकारान्तः शब्दः सिद्धः। प्रथमाविभक्तौ कथं निर्जर सु ऋत्वं विसर्गः निर्जरः विशेषः नास्ति। ततः निर्जर औ वृद्धिः निर्जरौ तत्रापि विशेषः नास्ति। अग्रे निर्जर अस् बहुवचने निर्जर अस इति स्थिते अग्रिमं सूत्रं जराया जरसन्नतरस्यां। जरा शब्दस्य जरस् वा स्यात् अजादौ विभक्तौ। जरा शब्दस्य जरस् इति आदेशः विकल्पेन भवति अजादौ विभक्तौ परतः। इदानीं प्रश्नः अत्र निर्जर शब्दः खलु अस्ति। जरा शब्दः नास्ति एव अतः जरायाः जरस् इत्युक्तम्। अयं तु निर्जर शब्दः। जरा शब्दः नास्ति निर्जर इति वर्तते। अतः जरसादेशः अत्र कथं भवितुमर्हति इति प्रश्ने उत्तरमुच्यते इदमेव मया पूर्वमपि उक्तं पदाङ्गाधिकारे तस्य च तदन्तस्य च। वर्णाश्रमेतर इत्यत सर्वनामान्तात् इति विवरणं कृतं।
तत्रापि एषा एव परिभाषा प्रवर्तते। पदाङ्गाधिकारे तस्य च तदन्तस्य च इदं सूत्रं पश्यन्तु। जरायाः जरसंज्ञतरस्य इति सूत्रं सप्तमे अध्याये द्वितीयपादे अस्ति। अर्थात् अङ्गाधिकारे वर्तते। अंगाधिकारे वर्तते चेत् तदन्तस्य ग्रहणं भवति। तस्य तदन्तस्य च ग्रहणम् अर्थात् जराशब्दादपि जरसादेशः भवति, जराशब्दान्तादपि जरसादेशः भवति। तस्य तदन्तस्य च एवञ्च जराशब्दान्तादपि जरसादेशः इति अर्थः अनया परिभाषया प्राप्यते। पद अंग अधिकारे पदाधिकारः अपि कश्चन अस्ति 8मे अध्याये। अंगाधिकारः षष्ठाध्यायस्य चतुर्थपादतः आरभ्यते। पद अंग अधिकारे पदाधिकारे अंगाधिकारे च तस्य तदन्तस्य च ग्रहणम् इति परिभाषायाः अर्थः। एवञ्च तदन्तस्य ग्रहणम् अतः निर्जर शब्दः चेदपि अत्र जरसादेशः प्राप्तः। किन्तु कस्य स्थाने भवति इति प्रश्नः। जरस्य आदेशः अनेकाल् अनेकाल् षित् सर्वस्य एवञ्च सम्पूर्णस्य निर्जर शब्दस्य स्थाने जरसादेशः प्राप्तः। सम्पूर्णस्य स्थाने जरसादेशे प्राप्ते तदा अन्या काचित् परिभाषा वर्तते। निर्दिश्यमानस्य आदेशाः भवन्ति। सूत्रे यः निर्दिष्टः तस्य स्थाने एव आदेशः। तदन्तस्य ग्रहणं भवति किन्तु आदेशः तदन्तस्य न। आदेशः सूत्रे यः निर्दिष्टः तस्य स्थाने एव। सूत्रे कः निर्दिष्टः? जरायाः इति निर्देशः वर्तते। अतः जराशब्दस्य स्थाने एव जरसादेशः, सम्पूर्णस्य स्थाने न। एवञ्च निर्जर इत्यस्ति, तत्र जर इत्यस्य स्थाने एव जरसादेशः, अतः निर्जरस् इति भवेत्। निर् इति अवशिष्यते, निर् इत्यस्य स्थाने आदेशः न भवति। निर्जरस् इति रूपम्। अस्तु, जर इत्यस्य जरस् इत्यादेशः। एवञ्च निर्दिश्यमानस्य आदेशः भवन्ति। सूत्रे यः साक्षात् निर्दिष्टः तस्य स्थाने एव आदेशः भवति, अतः जराशब्दस्य स्थाने एव आदेशः। यदि एवम् उच्यते निर्दिश्यमानस्य आदेशः भवति इति, सूत्रे जराशब्दः निर्दिष्टः आकारान्तः। उदाहरणे जर इति अकारान्तः शब्दः वर्तते। निर्दिश्यमानस्य खलु आदेशः भवेत्। सूत्रे आकारान्तः शब्दः निर्दिष्टः, उदाहरणे अकारान्तः शब्दः वर्तते, अतः कथं वा जरसादेशः भवति इति पुनः प्रश्नः। निर्दिश्यमानः उदाहरणे नास्ति। जर इति ह्रस्वाकारान्तः शब्दः वर्तते, अतः उच्यते एकदेशविकृतम् अनन्यवत्। एषापि परिभाषा एव। एकदेशविकृतम् अनन्यवत्। एकदेशविकारः जातः चेत् सः अन्यः इति न परिगण्यते। न अन्यवत्, अन्यः न, अन्यवत् न। जरा इति शब्दः एकदेशविकारः, एकस्मिन् अंशे विकारः जातः, परिवर्तनं जातम्। आकारः आसीत्, ह्रस्वः आकारः आदिष्टः वर्तते, अतः जर इति जातम्। एकदेशविकारः जातः इति कारणात् अयम् अन्यः शब्दः इति परिगणयितुं न शक्यते। अर्थात् अयं जराशब्दः एव। अतः एकदेशविकारे अपि जरायाः जरस् आदेशः भवत्येव। उदाहरणं दीयते। छिन्नपुच्छे अपि शुनि श्वत्व व्यवहारवत् इति।
शुनकस्य पुच्छं छिन्नं चेत् सः शुनकः न इति कोऽपि न वदति। एकदेशविकारः जातः, पुच्छं नास्ति, अतः अयं शुनकः एव न इति व्यवहारः न भवति। सः शुनकः इत्येव व्यवह्रियते। एवम् एकदेशविकारेपि अन्यः न अनन्यवत् इति लोकप्रसिद्धमिदं। तदेव परिभाषात्वेन व्याकरणे स्वीकृतमस्ति। अतः जराशब्दः अत्र अस्ति चेदपि अयं जराशब्दः एव एकदेशविकारः जातः, किन्तु अयम् अन्यः न। अतः जर इत्यस्य स्थाने जरसादेशे कृते निर्जरस् इति रूपं जातं। निर्जरस् अस् इति प्रत्ययः, निर्जरस् अस् निर्जरसः इति बहुवचनम्। जरायाः जरस् अन्यतरस्याम् इत्यस्ति। विकल्पेन जरसादेशः, पक्षे रामशब्दवत्। एवञ्च निर्जरसः अथवा निर्जराः इति रूपद्वयं प्रथमाविभक्तौ बहुवचने। अस्तु, एकदेशविकृतस्य अनन्यत्वात् जरशब्दस्य जरस् निर्जरसौ निर्जरसौ इत्यत्रापि मया औ प्रत्ययः तदपि त्यक्तम्। अजादिप्रत्ययः, अजादिप्रत्यये परे जरसादेशः, तत्रापि रूपद्वयमस्त्येव। निर्जरौ निर्जरसौ जरसादेशः तत् द्विवचनेपि अस्ति, बहुवचनेपि अस्ति। अजादिप्रत्यये परे निर्जरसः निर्जराः। अस्तु, अग्रे द्वितीया विभक्तिः निर्जरं निर्जरसम्। अम् अजादिप्रत्ययः, अतः जरसादेशः। निर्जरौ निर्जरसौ निर्जरान् निर्जर निर्जर तत्र जरसादेशः भवति चेत् निर्जरसः इत्येव रूपं द्वितीया विभक्तौ। जरसादेशः नास्ति चेत् तदा रामशब्दवत् निर्जरान्। अस्तु, निर्जरसः निर्जरान्। एवञ्च जरसादेशः अस्ति चेत् प्रथमाविभक्तौ द्वितीयाविभक्तौ च समानं रूपं निर्जरसः निर्जरसः इत्येव। जरसादेशः नास्ति चेत् रामशब्दवत्। अस्तु, अग्रे तृतीया विभक्तिः। तृतीया विभक्तौ किं भवति? निर्जर टा। अत्र प्रश्नः, रामशब्दे किं कृतमासीत्? टा इत्यस्य स्थाने इन इति आदेशः कृतः रामेण इत्यत्र। अत्रापि इन इति आदेशः भवति वा इति प्रश्नः। किन्तु इन इति आदेशः न भवति। किमर्थं न भवति? टाङ्गसिङ्गसामिनात्स्याः इति सूत्रापेक्षया जरायाः जरसन्नतरस्याम् इति परसूत्रं। विप्रतिषेधे परं कार्यम्। आदौ परसूत्रं भवेत्। परसूत्रेण जरसादेशे कृते निर्जरस् इति रूपम्। इदानीं सकारान्तः अयं शब्दः इति कारणात् टाङ्गसिङ्गसामिनात्स्याः इति सूत्रं न प्रवर्तते। अदन्तादेव ते आदेशः। एवं सकारान्तः, अतः आदेशः न भवति। निर्जरसा इति रूपम्। तदेव उक्तम्, इनादीन् बाधित्वा परत्वात् जरस् निर्जरसा। पक्षे निर्जरेण इत्यस्त्येव रामशब्दवत्। निर्जरसा निर्जरेण निर्जराभ्यां निर्जरैः। चतुर्थी निर्जर ङे जरसादेशः निर्जरसे। पक्षे निर्जराय जरसादेशपक्षे ङेर्यः न प्रवर्तते, परत्वात् जरस्। अत्रापि निर्जराभ्यां निर्जरेभ्यः। पंचमी निर्जरसः। साक्षात् अत्र इदं दर्शयामि, पुस्तकमेव। अत्र पश्यन्तु, सुलभं भवति। निर्जरः निर्जरसौ निर्जरौ। निर्जरसः निर्जराः। निर्जरसं निर्जरं। निर्जरसौ निर्जरौ। निर्जरसः निर्जरान्। तृतीया विभक्तिः निर्जरसा निर्जरेण।
निर्जराभ्यां हलादिप्रत्ययः अतः जरसादेशः नास्ति रामशब्दवत् निर्जरैः रामशब्दवत् निर्जरसे अजादिप्रत्ययः जरसादेशे कृते निर्जरसे जरसादेशः नास्ति चेत् रामशब्दवत् निर्जराय निर्जराभ्यां निर्जरेभ्यः पंचमी निर्जरसः अथवा निर्जरात् निर्जराभ्यां निर्जरेभ्यः षष्ठी निर्जरसः अत्रापि स्य इत्यादेशः न भवति जरसादेशपक्षे स्य इत्यादेशः नास्ति आदौ जरसादेशः एव निर्जरसः पक्षे निर्जरस्य निर्जरसोः पक्षे रामशब्दवत् निर्जरयोः निर्जरसाम् अत्रापि नुडागमः न भवति जरसादेशपक्षे पक्षे निर्जराणां निर्जरसि सप्तमी पक्षे रामशब्दवत् निर्जरे निर्जरसोः निर्जरयोः निर्जरेषु अत्र एकमेव रूपं संबोधने हे निर्जर रामशब्दवत् अग्रे द्विवचने बहुवचने च रूपद्वयं निर्जरसो निर्जरौ निर्जरसः निर्जराः सकारान्त शब्दवत् दृश्यते सत्यं जरसादेशः अस्ति चेत् हलन्त शब्दवत् प्रक्रिया यद्यपि अजन्ता शब्दः अयं किन्तु जरसादेशे कृते सकारान्तः भवति अतः हलन्त शब्दवदेव रूपाणि भवन्ति निर्दिष्टे इत्युक्ते किम् निर्दिष्ट निर्दिश्यमान इत्यत्र प्रायः निर्दिष्ट इत्यस्य कः अर्थः इति निर्दिष्टः नाम उल्लिखितः उक्तः इत्यर्थः इति सामान्यः अर्थः एवञ्च निर्दिष्टः साक्षात् उक्तः निर्दिष्टः सूत्रे साक्षात् कः उक्तः जरायाः इति पदमस्ति जराशब्दः साक्षात् उक्तः अतः निर्दिष्टः सः जराशब्दः निर्दिष्टः इति साक्षात् यः उक्तः सः निर्दिष्टः इति निर्दिश्यमानः नाम साक्षात् यः उक्तः सः तस्य स्थाने आदेशाः भवन्ति इति अस्तु अन्यः कोऽपि प्रश्नः अस्ति वा निर्जर शब्दस्य प्रक्रिया समाप्ता अग्रे पक्षे हलादौ च रामशब्दवत् जरसादेशे अकृते रामशब्दवत् हलादौ प्रत्ययपरे अपि रामशब्दवत् अत्र कश्चन विचारः वृत्तिकृता तु पूर्वविप्रतिषेधेन इनातोः इनातोः नाम तृतीयापक्तौ इना इति पंचम्याम् आत् इनातोः कृतयोः सन्निवात परिभाषया अनित्यत्वमाश्रित्य जरसि कृते निर्जरसिनः निर्जरसाः इति रूपे न तु निर्जरसा निर्जरसः इति केचित् इत्युक्तम् तथा भिसि निर्जरसैः इति रूपान्तरम् उक्तम् तदनुसारिभिः षष्ठेकवचने निर्जरस्य इत्येव रूपम् इति स्वीकृतम् एतच्च भाष्यविरुद्धम् एवञ्च कैश्चित् वृत्तिकृत नाम सूत्रस्य वृत्तिकृत प्रायः काशिकायां भवेत् इदं तत्र किम् उक्तमस्ति निर्जरसिनः इति रूपं साधितं तृतीयाभक्तौ टाङ्गसिंहसाम् इनात्स्याः इति इना इत्यादेशः भवति खलु रामेण इत्यत्र इना इत्यादेशः अस्ति एवं निर्जरशब्दात् इना इति आदेशः अपि भवति जरसादेशः अपि भवति इति तैः उक्तम् इना इति आदेशः अपि अस्ति जरसादेशः अपि अस्ति अतः निर्जरसिन इति रूपम् इति वृत्तिकृता उक्तमस्ति तृतीयाभक्तौ निर्जरसिन इति रूपम्
एवं निर्जरसात् पंचमे भक्तौ रामात् इत्यत्र यथा आत् इत्यपि आदेशः भवति जरसादेशः अपि भवति कार्यद्वयमपि अतः निर्जरसात् इति रूपम् इत्युक्तम् अस्माभिः कथं रूपं साधितं हलन्त शब्दवत् रूपं साधितं निर्जरसा निर्जरसः इति रूपं कृतमासीत् किन्तु निर्जरसिना निर्जरसात् इति रूपे भवतः इति वृत्तिकृता उक्तम् केचिदिति उक्तं सर्वैः न केचन एवं प्रक्रियां वदन्ति इति उक्तमस्ति एवं भिसि अर्थात तृतीया भक्तो बहुवचने रामे रामैः इत्यत्र यथा ऐस् आदेशः भवति तथा अत्रापि ऐस् आदेशः भवति जरसादेशः अपि भवति कार्यद्वयमपि अस्ति अतः निर्जरसैः इति रूपम् इति तृतीया भक्तौ रूपम् उक्तम् एवं षष्ठ्यां निर्जरस्य इति रूपम् उक्तम् निर्जरसः निर्जरस्य रूपद्वयमस्ति इति अस्माभिः इदानीं दृष्टम् किन्तु निर्जरस्य इति एकमेव रूपम् इति तैः उक्तम् इदं सर्वमपि भाष्यविरुद्धम् भाष्यं महाभाष्यम् अतः एतादृशानि रूपाणि न भवन्ति इदं सर्वं विरुद्धम् अतः इदं न वृत्तिकृता यदुक्तमस्ति केचन एवमपि प्रक्रियां वदन्ति इति इदम् असमीचीनम् एवं रूपाणि न वक्तव्यानि अस्तु अत्र कश्चन विषयः उक्तः अस्ति किम् इति चेत् सन्निपातपरिभाषायाः अनित्यत्वम् आश्रित्य इति एकं वाक्यमस्ति इदं किमर्थम् उक्तम् इति चेत् निर्जरशब्दात् इना इति भवति टाङ् असिङ्गसाम् इनात्स्याः इति टाङ् असिङ्गसाम् इनात्स्याः इति सूत्रं कथं प्रवर्तते अकारान्तः शब्दः चेदेव इना इत्यादेशः ह्रस्वाकारान्तः शब्दः अस्ति चेदेव इना इति आदेशः भवति अस्माभिः एषा परिभाषा पूर्वं पठिता सन्निपातलक्षणः विधिः अनिमित्तं तद्विघातस्य रामाय इत्यत्र प्रक्रियाकाले एषा परिभाषा उक्ता अत्र कथं सम्बन्धः अस्याः परिभाषायाः अकारान्तम् अङ्गमाश्रित्य इना इत्यादेशः भवति सः आदेशः अकारान्त अङ्गस्य नाशकः न भवति जरसादेशे कृते अकारान्तम् अङ्गं न लभ्यते जरसादेशे कृते सकारान्तं खलु भवति अङ्गं निर्जरस् इति भवति जरसादेशस्य निमित्तं किम् इन प्रत्ययः एव अजादौ प्रत्यये परतः एवञ्च अकारान्तम् अङ्गमाश्रित्य प्रवृत्तः इनादेशः अकारान्त अङ्गस्य नाशकः न भवति अर्थात् जरसादेशस्य निमित्तं न भवति इति परिभाषायाः अर्थः एवञ्च इनादेशे कृते जरसादेशः न भवेत् किन्तु एते किं कुर्वन्ति केचन तस्याः परिभाषायाः अनित्यत्वम् आश्रित्य सा परिभाषा अपि अनित्या अतः जरसादेशः अपि भवति इति ते स्वीकुर्वन्ति अन्यथा इनादेशे कृते जरसादेशः न भवेत् परिभाषया तस्याः अनित्यत्वम् आश्रित्य जरसादेशमपि कृत्वा निर्जरसिना इति रूपं केचन वदन्ति इदं सर्वम् असमीचीनम् अस्तु पुनः एकवारं वाक्यं पठामि तत्रापि प्रश्नाश्चेत् पृच्छन्तु वृत्तिकृता तु पूर्वविप्रतिषेधेन इनातयोः कृतयोः अत्र पूर्वविप्रतिषेधेन इति अस्ति इदं पूर्वस्मिन् पृष्ठे अस्ति पदं पूर्वविप्रतिषेधेन इति किमर्थं पूर्वविप्रतिषेधेन इत्युक्तं टाङ्गसिंहसामिनात्स्याः सूत्रम् अष्टाध्याय्यां पूर्वमस्ति जरायाः जरसन्नितरस्याम् इति परसूत्रम् अतः परत्वात् जरसादेशः एव भवेत् किन्तु पूर्वसूत्रस्य प्रवृत्तिः स्वीक्रियते तैः अतः पूर्वविप्रतिषेधः परविप्रतिषेधः न विप्रतिषेधे परं कार्यं
परं कार्यं यदि प्रवर्तते इति उच्यते तर्हि परविप्रतिषेधः इति कथ्यते। परकार्यं न प्रवर्तते पूर्वकार्यं प्रवर्तते इति यदि उच्यते तर्हि पूर्वविप्रतिषेधः इति व्यवह्रियते। वृत्तिकृता येषां विषये उक्तं ते किं कुर्वन्ति पूर्वविप्रतिषेधं स्वीकुर्वन्ति। पूर्वसूत्रं चेदपि तदेव आदौ प्रवर्तते इति वदन्ति। अतः पूर्वप्रतिषेधेन इनातयोः कृतयोः सन्निपातपरिभाषायाः अनित्यत्वम् आश्रित्य सन्निपातपरिभाषया जरसादेशः न भवेत्। तस्याः अनित्यत्वम् आश्रित्य जरसादेशमपि कृत्वा निर्जरसिना निर्जरसात् इति रूपे तृतीयाविभक्तौ पञ्चमीविभक्तौ न तु निर्जरसा निर्जरसः इति केचित् इति उक्तम्। तथा भिसि तृतीयाविभक्तौ बहुवचने निर्जरसैः इति रूपान्तरम् उक्तम्। तदनुसारिभिः ये इदं सर्वम् उक्तवन्तः तैः षष्ठी एकवचने निर्जरस्य इत्येव रूपम् इति स्वीकृतम्। एतच्च इदं सर्वं भाष्यविरुद्धम्। अतः यथा अस्माभिः रूपाणि दृष्टानि तथैव समीचीनानि। अस्तु। एवञ्च निर्जरशब्दः समाप्तः। अग्रिमः अकारान्तः पुल्लिङ्गः पादशब्दः। तद्विषये अग्रिमे पाठे पश्यामः। मुनित्रयं नमस्कृत्य तदुक्ते परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। प्रश्नाश्चेत् गूगल् गणेपि योजयितुं शक्नुवन्ति।